Namaskaram. You're watching SlokaEL, a channel dedicated to help you chant better and like a pro. We are learning Sundara Kandam. In this session, we will be learning Shloka number 41 to 50 from the first Sargam. Let's get started. अनेनैव हि वेगेन गमिष्यामि सुरालयम् यदि वा त्रिदिवे सीतां न द्रक्ष्यामि कृतश्रमः बद्ध्वा राक्षसराजान मानयिष्यामि रावणम् सर्वथा कृतकार्योऽहमेष्यामि सह सीतया आनयिष्यामि वा लङ्कां समुत्पाट्य स रावणाम्। एवमुक्त्वा तु हनुमान् वानरो वानरोत्तमः उत्पपाताथ वेगेन वेगवानविचारन् सुपर्णमिव चात्मानं मेने सकपिकुञ्जरः समुत्पतति वेगात्तु वेगात्ते नगरोहिणः संहृत्य विटपान् सर्वान् समुत्पेतुः समन्ततः समत्तकोयष्टिभकान् पादपान् पुष्पशालिनः उद्वहन्नुरुवेगेन जगाम विमलेम्बरे ऊरुवेगोत्थिता वृक्षा मुहूर्तं कपिमन्वयुः प्रस्थितं दीर्घमध्वानं स्वबन्धुमिव बान्धवाः तमूरुवेगोन्मथिताः सालाश्चान्ये नगोत्तमाः अनुजग्मुर्हनुमन्तं सैन्या इव महीपतिम् सुपुष्पिताग्रैर्बहुभिः पादपैरन्वितः कपिः हनुमान् पर्वताकारो बभूवाद्भुतदर्शनः सारवन्तोऽथ ये वृक्षान्यमज्जन् लवणाम्भसि भयादिव महेन्द्रस्य पर्वतावरुणालये. Now let me chant each line in a single breath. Don't break the line if possible to feel better vibrations. अनेनैव हि वेगेन गमिष्यामि सुरालयम् यदि वा त्रिदिवे सीतां न द्रक्ष्यामि कृतश्रमः बद्ध्वा राक्षसराजानमानयिष्यामि रावणम् सर्वथा कृतकार्योऽहमेष्यामि सह सीतया अनायिष्यामि वा लङ्कां समुत्पाट्य स रावणाम्। एवमुक्त्वा तु हनुमान् वानरो वानरोत्तमः उत्पपाताथ वेगेन वेगवानविचारयन् सुपर्णमिव चात्मानं मेने सकपिकुञ्जरः समुत्पतति वेगात्तु वेगात्ते नगरोहिणः संहृत्य विटपान् सर्वान् समुत्पेतुः समन्ततः। समत्तको यष्टिभकान् पादपान् पुष्पशालिनः उद्वहन्नुरुवेगेन जगाम विमलेऽम्बरे। ऊरुवेगोत्थिता वृक्षा मुहूर्तं कपिमन्वयुः प्रस्थितं दीर्घमध्वानं स्वबन्धुमिव बान्धवाः। तमूरुवेगोन्मथिताः सालाश्चान्ये नगोत्तमाः अनुजग्मुर्हणोमन्तं सैन्या इव महीपतिं। सुपुष्पिताग्रैर्बहुभिः पादपैरन्वितः कपिः हनूमान् पर्वताकारो बभूवाद्भुतदर्शनः। सारवन्तोऽथ ये वृक्षान्यमज्जन्लवनाम्भसि भयादिव महेन्द्रस्य पर्वतावरुणालये। अनेनैव हि वेगेन अनेनैव हि वेगेन अनेनैव हि वेगेन गमिष्यामि सुरालयं गमिष्यामि सुरालयं गमिष्यामि सुरालयम्। अनेनैव हि वेगेन गमिष्यामि सुरालयम्। अनेनैव हि वेगेन गमिष्यामि सुरालयम्। यदि वा त्रिदिवे सीतां यदि वा त्रिदिवे सीतां यदि वा त्रिदिवे सीतां न द्रक्ष्यामि कृताश्रमः न द्रक्ष्यामि कृताश्रमः न द्रक्ष्यामि कृतश्रमः। यदि वा त्रिदिवे सीतां न द्रक्ष्यामि कृतश्रमः यदि वा त्रिदिवे सीतां न द्रक्ष्यामि कृतश्रमः। बद्ध्वा राक्षसराजान बद्ध्वा राक्षसराजान बद्ध्वा राक्षसराजान मानयिष्यामि रावणं मानयिष्यामि रावणं मानयिष्यामि रावणं। बद्ध्वा राक्षसराजान मानयिष्यामि रावणं बद्ध्वा राक्षसराजान मानयिष्यामि रावणं। सर्वथा कृतकार्योह सर्वथा कृतकार्योह सर्वथा कृतकार्योह मेष्यामि सह सीतया मेष्यामि सह सीतया मेष्यामि सह सीतया। सर्वथा कृतकार्योह मेष्यामि सह सीतया सर्वथा कृतकार्योह मेष्यामि सह सीतया। आनयिष्यामि बालङ्काम् आनयिष्यामि बालङ्काम् आनयिष्यामि बालङ्काम् समुत्पाट्य स रावणाम् समुत्पाट्य स रावणाम् समुत्पाट्य स रावणाम्। आनयिष्यामि बालङ्कां समुत्पाट्य स रावणाम् आनयिष्यामि बालङ्कां समुत्पाट्य स रावणाम्। एवमुक्त्वा तु हनुमान् एवमुक्त्वा तु हनुमान् एवमुक्त्वा तु हनुमान् वानरो वानरोत्तमः वानरो वानरोत्तमः वानरो वानरोत्तमः। एवमुक्त्वा तु हनुमान् वानरो वानरोत्तमः एवमुक्त्वा तु हनुमान् वानरो वानरोत्तमः। उत्पपाताथ वेगेन उत्पपाताथ वेगेन उत्पपाताथ वेगेन उत्पपाताथ वेगेन उत्पपाताथ वेगेन वेगवान् विचारयन् वेगवान् विचारयन् वेगवान् विचारयन्। उत्पपाताथ वेगेन वेगवान् विचारयन्। उत्पपाताथ वेगेन वेगवान् विचारयन्। सुपर्णमिव चात्मानं। सुपर्णमिव चात्मानं। सुपर्णमिव चात्मानं। मेने स कपिकुञ्जरः। मेने स कपिकुञ्जरः। मेने स कपिकुञ्जरः। सुपर्णमिव चात्मानं मेने स कपिकुञ्जरः। सुपर्णमिव चात्मानं मेने स कपिकुञ्जरः। समुत्पतति वेगात्तु। समुत्पतति वेगात्तु। समुत्पतति वेगात्तु। वेगात्ते नगरोहिणः। वेगात्ते नगरोहिणः। वेगात्ते नगरोहिणः। समुत्पतति वेगात्तु वेगात्ते नगरोहिणः। समुत्पतति वेगात्तु वेगात्ते नगरोहिणः। संहृत्य विटपान् सर्वान्। संहृत्य विटपान् सर्वान्। संहृत्य विटपान् सर्वान्। समुत्पेतुः समन्ततः। समुत्पेतुः समन्ततः। समुत्पेतुः समन्ततः। संहृत्य विटपान् सर्वान् समुत्पेतुः समन्ततः। संहृत्य विटपान् सर्वान् समुत्पेतुः समन्ततः। समत्तको यष्टिभकान्। समत्तको यष्टिभकान्। समत्तको यष्टिभकान्। पादपान् पुष्पशालिनः। पादपान् पुष्पशालिनः। पादपान् पुष्पशालिनः। समत्तको यष्टिभकान् पादपान् पुष्पशालिनः। समत्तको यष्टिभकान् पादपान् पुष्पशालिनः। उद्वहन्नुरुवेगेन। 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 जगाम विमलेम्बरे। जगाम विमलेम्बरे। जगाम विमलेम्बरे। उद्वहन्नुरुवेगेन जगाम विमलेम्बरे। उद्वहन्नुरुवेगेन जगाम विमलेम्बरे। जगाम विमलेम्बरे। ऊरुवेगोत्थिता वृक्षा। ऊरुवेगोत्थिता वृक्षा। ऊरुवेगोत्थिता वृक्षा। मुहूर्तं कपिमन्वयुः। मुहूर्तं कपिमन्वयुः। मुहूर्तं कपिमन्वयुः। ऊरुवेगोत्थिता वृक्षा मुहूर्तं कपिमन्वयुः। ऊरुवेगोत्थिता वृक्षा मुहूर्तं कपिमन्वयुः। प्रस्थितं दीर्घमध्वानं। प्रस्थितं दीर्घमध्वानं। प्रस्थितं दीर्घमध्वानं। स्वबन्धुमिव बान्धवाः। स्वबन्धुमिव बान्धवाः। स्वबन्धुमिव बान्धवाः। स्वबन्धुमिव बान्धवाः। स्वबन्धुमिव बान्धवाः। प्रस्थितं दीर्घमध्वानं स्वबन्धुमिव बान्धवाः। प्रस्थितं दीर्घमध्वानं स्वबन्धुमिव बान्धवाः। तमूरुवेगोन्मथितास्। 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 सालाश्चान्येन गोत्तमाः। सालाश्चान्येन गोत्तमाः। सालाश्चान्येन गोत्तमाः। तमूरुवेगोन्मथिताः सालाश्चान्येन गोत्तमाः। तमूरुवेगोन्मथिताः सालाश्चान्येन गोत्तमाः। अनुजग्मुर्हनुमन्तम्। अनुजग्मुर्हनुमन्तम्। अनुजग्मुर्हनुमन्तं सैन्या इव महीपतिम्। सैन्या इव महीपतिं, सैन्या इव महीपतिम्। अनुजग्मुर्मनुमन्तं सैन्या इव महीपतिम्। अनुजग्मुर्हनुमन्तं सैन्या इव महीपतिम्। सुपुष्पिताग्रैर्बहुभिः। सुपुष्पिताग्रैर्बहुभिः, सुपुष्पिताग्रैर्बहुभिः। पादपैरन्वितः कपिः। पादपैरन्वितः कपिः, पादपैरन्वितः कपिः। सुपुष्पिताग्रैर्बहुभिः पादपैरन्वितः कपिः। सुपुष्पिताग्रैर्बहुभिः पादपैरन्वितः कपिः। हनुमान् पर्वताकारो। हनुमान् पर्वताकारो, हनुमान् पर्वताकारो। बभूवाद्भुतदर्शनः। बभूवाद्भुतदर्शनः, बभूवाद्भुतदर्शनः। हनुमान् पर्वताकारो बभूवाद्भुतदर्शनः। हनुमान् पर्वताकारो बभूवाद्भुतदर्शनः। सारवन्तोऽथ ये वृक्षा। सारवन्तोऽथ ये वृक्षा, सारवन्तोऽथ ये वृक्षा। सारवन्तोऽथ ये वृक्षा। सारवन्तोऽथ ये वृक्षा। ये वृक्षान्यमज्जन्लवनाम्भसि। ये वृक्षान्नमज्जन् न्यमज्जन्लवनाम्भसि। सारवन्तोऽथ ये वृक्षान्यमज्जन्लवनाम्भसि। सारवन्तोऽथ ये वृक्षान्यमज्जन्लवनाम्भसि। भयादिव महेन्द्रस्य। भयादिव महेन्द्रस्य, भयादिव महेन्द्रस्य। पर्वतावरुणालये। पर्वतावरुणालये, पर्वतावरुणालये। भयादिव महेन्द्रस्य पर्वतावरुणालये। भयादिव महेन्द्रस्य पर्वतावरुणालये।